ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदश्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदश्रीं ह्रीं श्रीं ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदश्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदश्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाये પ્રસિદા પ્રસિદ શ્રીં હ્રીં શ્રીં મહાલક્ષ્મ્યે નમઃ ૐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदश्रीं ह्रीं श्रीं लक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः